प्रजरायारण्यानपते नमो नमः सकाविद्भ्यो जिघ्राग्रसद्भ्यो कृष्णतापते नमो नमः शमभ्यो न कंजरभ्यो प्रकृतानपते नमो नमः कृष्णेगिरित्राय कुलिञ्चानापते नमो नमः ओ नमो नमः तन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयच्छद्भ्यो विश्रियज्ञश्च वो नमो नमः सद्भ्यो विद्यज्ञश्च वो नमो नमः आसीनेभ्यः शयानेभ्यश्च वो नमो नमः स्वपद्भ्यो तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः स्वेभ्यो अस्मद्भ्यश्च वो नमः व्याधिनेभ्यो उग्राभ्यश्च महतीभ्यश्च वो नमो नमः वृषभ्यो वृषपतिभ्यश्च वो नमो नमः वादेभ्यो व्रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विश्वरूपेभ्यश्च वो नमो नमः महद्भ्याक्षोल्लकेभ्यश्च वो नमो नमः रथिभ्यो रथेभ्यश्च वो नमो नमः रथेभ्यो रथपतिभ्यश्च वो नमो नमः श्रेयाभ्यश्च नानिभ्यश्च वो नमो नमः स्तक्षभ्यो रथयारेभ्यश्च वो नमो नमः रथेभ्यश्च वो नमो नमः प्रजिष्टेभ्यो निषादेभ्यश्च वो नमो नमः ईश्वरेभ्यो धन्वकृभ्यश्च वो नमो नमः मुनिभ्यश्च मुनिभ्यश्च वो नमो नमः स्वाभ्यस्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्माय च पशुपतये च नमो नीलग्रीवाय च निगण्ठाय च नमः कपर्दिने च विजप्तकेशाय च नमः सहस्राक्षाय च सकलधन्वने च नमो गृहाय च नमः विष्णुवाय च स्मते च नमो हस्ताय च वामनाय च नमो भरते च वर्षीशे च नमो बुधाय च नमो प्रियाय च प्रथमाय च सीभ्याय च नमो उद्याय च वस्मन्याय च नमो स्रोतस्याय दीप्त्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमो प्रभयाय च परजाय च नमो पंचमाय च पगल्भाय च पुण्याय च नमो शोभ्याय च प्रसव्याय च नमो याम्याय च क्षेम्याय च नमो वर्याय च खर्याय च श्लोक्याय च अवसान्याय च नमोन्याय च कक्षाय च नमो सर्वाय च प्रतिसर्वाय च शास्त्राय च स्वराय च वभिन्दते च नमो वर्मिणे च प्रोधने च नमो बिल्विने च कवचने च नमो स्मृताय च स्मृतेनाय च नमो दुन्दुभ्याय च हरण्याय च नमो दृष्टिवे च प्रमुखाय च नमो धोताय च प्रहिताय च नमो शगिणे च श्रीमते च नमस्ते इष्णेतवे नमस्ताय धासतिमे च मसृत्याय च पत्याय च नमः कात्याय च नीत्याय च नमो सूर्याय च सरस्याय च नमो नाद्याय च वसन्ताय च कुप्त्याय च वर्षाय च नमो मेघ्याय च विद्युत्याय च मीध्याय तत्याय च नमो वात्याय च रेश्म्याय च नमो वास्तव्याय च वास्तवाय च रुद्राय च नमः स्थानुराय च अरुणाय च नमः चन्द्राय च पशुपते च मुद्राय च हेमाय च नमो अग्रेवधाय च दूरेवधाय च नमो हन्त्रे च हनियशे च नमो क्षेभ्यो हरिकेशेभ्यो नमः कालाय नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च महेश्वराय च सुराय च पूज्याय च नमः पार्याय च बाल्याय च नमः प्रकरणाय च क्षोत्रणाय च मातार्याय च लाद्याय च मशिष्ट्याय च फेन्याय च मत्स्यरत्याय च प्रवहार्याय च नमः मिथुनसराय च क्षणाय च नमः कपर्दिने च पौष्याय च नमः गौष्ठ्याय च बीजाय च नमः तल्प्याय च बीजाय च नमः कात्याय च गह्वरेष्ठाय च नमो हृदयाय च वेश्याय च रजिष्याय च नमः सुष्ट्याय च हृत्याय च नमः लोप्याय च लोप्त्याय च नमः ऊर्व्याय च सूर्याय च नमः पत्न्याय च पनसित्याय च नमः पवरमाणाय च विष्णुते च नमः अत्यते च प्रख्यदते च नमः वक्त्रकेभ्यो नमः विच्छिन्नकेभ्यो नमः विच्छिन्नस्तेभ्यो नमः नरस्तेभ्यो नमः विवक्तेभ्यः द्रापे अन्धस्पदे दरिद्रं निर्लोहिताय येषां पुरुषाणां येषां वसूनामाभिर्मा भौमये शान्तिञ्जनामोऽस्तु शिवास्वाहवेशजी शिवारुद्रस्य वेशयितयानं युवते मामुद्राय कृते कवर्तिने क्षेत्राय प्रभरामहे मतिं चतुष्पदिस्तं कृष्णग्रामे अस्मनाथं मृडान्तरोतलामे स्मृति क्षेद्भिरायनो शान्तिते चन्द्रयोश्चमराय जय पिता तपस्यामसौरभ्रप्रणीतौ स्मृतमानार्भकं मानक्षन्तमतमानुक्षितं मानवधे पितरं मातमातरं प्रियमानस्तमोदिरीशः मानस्तोके तनये मानायुष्मानो घोषमानस्वे श्रीरिषः प्रभावितवदिर्हक्ष्मतो नमसा विधेमते आरात्ते दोघ्नमतपुरुषज्ञे क्षयद्भिराय समनमस्मेते अस्तु कक्षा च नजो प्रुह्यता च न सन्नयच्छद्गुरहास्तु हि श्रुतङ्गक्षरं युवान् मृगन्नभयमवात्मकम् ृढाजिरकृतवान्यन्ते अस्मिन्नवसेनाः पर्णवृत्रस्य तरुणक्षपत्वेषसुमकरहायोः मेढुस्तकधनयामेढुश्रमस्वतमस्योस्मना परमे वृक्षायदिन्धाय कृतमतानाचरणा किम्बिप्रदागी नमस्तेऽस्तु भगवः यास्ते सहस्रक्षेतयोन्यमस्मिन् तताः सहस्राणि सहस्रराबाहुवोस्तव एतयः भगवप्राचीनामुखाकृति सहस्राणि सहस्रसोय रुद्राजभूम्यां तेषां सहस्रयोजनवधन्वान् तन्मसी अस्मिन् हत्यन्नवेन्तर्क्षे भव सर्वादक्षमाचलाः नीलग्रीवास्यकण्ठा जगमुद्रा उपस्थिताः ये वृक्षेषु तस्मिञ्जरा नीलग्रीवाविलोहिताः ये भूतानामधिपतयविषकातकवर्गणाः ये अन्ये विद्यन्ते पात्रेषु पिबतोजनानो ये तीर्थानि प्रचरन्त श्रुतावन्तानि शङ्गिलाः ये एतावन्तश्च भूयाग्निश्चतुसोदरावतस्थिरे तेषां सहस्रयोजनवधन्वान् तन्मसि ये पृथिव्यां ये अन्तरिक्षे ये दिव्ये शामन्मनुलातो वर्षमिष्वस्तेभ्यो दशप्राचेर्दशक्षणादशप्रदे चेर्दसोदि चेर्दसोद्वास्तेभ्यो जयन् विस्मयश्च नमोद्वेष्टं भोजं जय ददामि त्र्यम्बकं निजामहे सुगन्धिं पुष्पवर्धनं उर्वारुकं क्षेमं लता
ददातु विश्वापनाग्ने तस्मै रुद्राय नमोऽस्तु ओम शान्ति शान्ति शान्तिः नमस्ते धन्वने बाहुभ्यामते ते नमः या दिशस्वतमा शुभं बभूवते तन्हो च वातर्व्याया तवदया नोरतनुडया प्रघोरापापदासिनीतया सर्वाशन्तमया गिरिसन्ताभिषाकसीः यामिषिङ्गिरसन्तहस्ते वृक्षस्तवे शिवाङ्गिरत्रदां प्रवाहिं ते पुरजगत् गिरिकाख्यावदामसि यथा न सर्वं जगदेक्ष्मकं सनास्ताभ्यमोचतजवक्ताप्रथमदेव्याभिषकाहेतु सर्वां धान्याः अरुणबन्धुष्टमङ्गलाः ये चेमाकं रुद्रापतो दक्षुश्रुताः सहस्रसोपे शान्येण मेहे असव्यवसत्पतिनीलग्रीवविलोहिताः अदृसन्नदृसन्नधार्याः भूतेन विश्वाभूतानि स्वदृष्टं याज्ञः नमोऽस्तु नीलग्रीवाय सह द्राक्षाय मीलिके प्रपञ्चधन्वनस्मयोरात्मयोज्यां यास्ते हस्तुष्वप्राता भगवपावदत्यतः स्पन्दहस्राक्षसिते शिधे निशीर्य शल्यानां विज्जन्तरक्कपर्तिन अविशल्यापाणवाग्मताने सन्न्यस्येषु आभृष्णजगनीयाते हेतर्मिष्टमस्ते बभूवते तन्होत यास्मान् विस्पतस्पमयक्ष्मयाभिधायानाभ्यामते नमो बाहुभ्यान्तमधन्वने पदते धन्वने तस्मान् वृणके विश्वतावतो यशस्तवायस्मिन्निदेहितं नमस्ते विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यबाहवे सेनान्ये दिशाञ्जपतये नमो नमः वृक्षेभ्यो हरिकेशेभ्यो पशूनामपतये नमो नमः सत्सञ्जयाय तुषीमते पतीनामपतये नमो नमः व्याधाय व्याधिनामपतये हरिकेशायापवेदने प्रस्थानामपतये नमो नमः भवसे हेत्ये जगताम्पतये नमो नमः रुद्राय तदाविनय क्षेत्राणाम्पतये नमो नमः श्रोतायाहंचाय वनानाम्पतये नमो नमः रोहितायस्तपतये वृक्षाणाम्पतये नमो नमः मन्त्रणे वाञ्जाय चक्षाणाम्पतये नमो नमः भवन्देवारिवस्ताय वटशीनाम्पतये नमो नमः उच्चैर्घोषाय नन्दयते पत्नीनाम्पतये नमो नमः कृष्णवेताय धावते सत्वनाम्पतये नमः नमस्ते सहनाय व्याधिनेनाम्पतये नमो नमः कृतपाय शङ्करे सेनानाम्पतये नमो नमः शङ्करनिष्ठे तस्कराणाम्पतये नमो नमः वञ्चते प्रवञ्चते स्थायुनाम्पतये नमो नमः विचिरवे प्रजायानाम्पतये नमो नमः श्रीकाविभ्यो दिवाञ्चद्यामकृतनाम्पतये नमो नमः शुभभ्यो नक्रन्दभ्यो प्रपुंसानाम्पतये नमो नमः श्रीकृष्णगिरित्राय कुलिञ्चाना पतये नमो नमः शुभद्रतन्वाभ्यश्च वो नमो नमः तन्मानेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आयुष्येभ्यो विश्रियेभ्यश्च वो नमो नमः वो नमो नमः आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्भ्यो जाग्रद्भ्यश्च वो नमो नमः स्थिष्टभ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः अस्वतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविध्यन्तिभ्यश्च वो नमो नमः गणाभ्यः सन्मतिभ्यश्च वो नमो नमः वृषेभ्यो दशपतिभ्यश्च वो नमो नमः व्रातेभ्यो रातपतिभ्यश्च वो नमो नमः गणेभ्यो गणपतिभ्यश्च वो नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमः आद्यहाक्षो लकेभ्यश्च वो नमो नमः रतिभ्यो रथेभ्यश्च वो नमो नमः रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यश्च वो नमो नमः क्षत्रुभ्यश्च सङ्गृहीतृभ्यश्च वो नमो नमः स्तक्षभ्योदकारेभ्यश्च वो नमो नमः कुलारेभ्यश्च वो नमो नमः कुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नमः इषुतृभ्यो धन्वभ्यश्च वो नमो नमः मृगैभ्यश्च वो नमो नमः स्वाभ्यस्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः शर्वाय च पशुपतये च नमः नीलग्रीवाय च श्रीकण्ठाय च नमः कपदिने च व्यप्तकेशाय च शतधन्वने च नमो गिरिसाच्य पिष्टाय च नमः मेढष्टमाय केशमते च नमो हस्वाय च वामनाय च नमः भ्रजे च वृषीषे च नमः वृद्धाय संवृद्धये च मौर्याय च प्रथमाय च नमः शीघ्राय शीभ्याय च नमः भूर्म्याय च वस्वन्याय च मस्रोतस्याय च दीप्त्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमो मध्यमाय च पकल्भाय च नमो जगन्याय च बुद्ध्याय च नमः शोभ्याय च प्रसव्याय च नमः याम्याय च क्षेम्याय च नमः वर्याय च खल्याय च नमः श्लोक्याय च अवसान्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आश्रयणाय च आसुराय च स्वराय च अभिर्गते च नमः वर्मिणे च रोधने च कवचने च श्रोताय च श्रोतजनाय च नमो दुन्दुभ्याय च हनन्याय च नमो तृष्णवे च प्रमुषाय च नमो धोताय च प्रहिताय च नमो शङ्कीर्णे च सुधमिते च नमस्ते कृष्णेशवे नमः स्वायुधा सुधन्मे च मसृत्याय च पत्याय च नमः कार्त्याय च दीप्याय च नमः सूर्याय च सरस्याय च नमो नाज्याय च वसन्ताय च वक्ष्याय च नमः वर्षाय च नमः मेघ्याय च विद्युत्याय च मीघ्याय च तक्याय च नमः वात्याय च रेश्म्याय च वास्तवाय च हर नमः सोमाय च रुद्राय च ताम्राय च अरुणाय च संगाय च वसन्ताय च मुक्ताय च भीमाय च नमः देवधाय दूरे वधाय च नमः आन्तरे च अनिशे च नमस्काराय नमः शम्भवे च मयोभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवतराय च मस्तीत्याय च कुल्याय च पाल्याय च वार्याय च चोत्रणाय च मातार्याय च आद्याय च मशिष्याय च प्रेण्याय च मशिरचाय च प्रभार्याय च निरिण्याय च प्रपत्याय च नमः किंसलाय च क्षयणाय च नमो गोष्ठ्याय च गृह्याय च वस्तल्प्याय च गेह्याय च मकार्च्याय च कप्परेष्ठाय च नमो हृदयाय च देश्याय च पांसव्याय च रजिष्याय च मसुष्याय च हरित्याय च लप्याय च भूर्म्याय च शूर्याय च नमः पद्याय च वनहृद्याय च नमः पगरमाणाय च भिघ्नते च नमः अक्षदते च प्रख्यदते च नमः कृतेभ्यो देवानागमनतेभ्यो नमः विक्षेणकेभ्यो नमः विचर्वक्तेभ्यो नमः नरहतेभ्यो नमः विवक्तेभ्यः
ग्रापे अंधस्पते दरिद्रनिरोहिता येषां पुरुषाणां येषां पशूनां भेर्मा रोम येषां किञ्चनामोऽस्तु याते रुद्रशिवातनो शिवा विश्वाह भेषजी शिवा रुद्रस्य भेषजे तयानमृजवसे यमाकं रुद्राय तपसे कवर्धने क्षेत्रीराय प्रभरामहे मतिं यदा न समषद्विपदे चतुष्पदे संपृष्टङ्ग्रामे अस्मन्नातरं मृडानुद्रोतमविस्कुले क्षेत्रीराय नमसावधेनते मानवधे पितर्मोत मातरं प्रियमानः सर्वोर्गीशः मानस्तोकेतनयमान आयुष्मान घोषमान स्वे श्रीशः वीरात्मानो रथभामितोगधीर्भष्मसाविधेमते आराध्य गोग्नोतपुरुषज्ञे क्षेत्रीराय नमस्मैते अस्तु रक्षा जनादिचिव गृह्यदात्मसमेच्छद्बुधाः तुहिस्रतङ्कर्तदं यवान् मृगङ्गभेममहर्णग्रं दृढादित्रस्तवान् अज्ञन्तस्मनवपन्तसेनाः करुणोस्मस्य हेतुर्नक्तपरत्वेषस्य तुमकरघायोः अवस्त्रामघवद्भस्तनश्वमेध्वस्तोकायतनयापडया मीढश्रमसमतमशिवारसम्ना भव परमेक्षायतनिधाय कृतमसानाचरणाकमिव प्रदायैः विक्रीजवनमस्ते अस्तु भगवः यास्ते सहस्रनिहतयोन्यमस्मिनुपन्तताः सहस्राणि सहस्रगाबाहुस्तव हेतयः तासां विशाल भगवत्प्राचीनमुखाकृति सहस्राणि सहस्रसो यद्राजभूम्यां सहस्रयोजन्मधन्वान्तर्मसि अन्नहत्यर्णवेऽन्तरिक्षे भवाधि नीलग्रीवाश्च त्रिकण्ठाः सर्वादक्षमाचराः नीलग्रीवाश्च त्रिकण्ठाः दिवकमुद्रोपसृताः ये वृक्षेषस्मिञ्जरा नीलग्रीवाविलोहिताः ये भूतानामधिपतयो विश्रिताशक्तवर्तिनः येनेषु विद्यन्ते पात्रेषु भोजनानो ये पदामत्रक्षे ये प्रदायभूताः ये तीर्थानि प्रचरन्तश्चान्तरं शङ्किनः ये तस्य भूयासस्य दिशोरत्रवतस्ते तेषां सहस्रयोजनमधन्वान्तर्मसि ये पृथिव्यां ये अन्तरिक्षे ये दिव्येषामन्नं वातावरणशमयुस्तेभ्यो दशप्रदे चेतसोऽधि चेतसोर्ध्वास्तेभ्यो नमस्ते नामडेते विष्णोयश्चनोद्वेष्टि त्र्यम्बकं यजामहे सुगन्धं पुष्टिवर्धनम् उर्वारुकमन्थनान् मुच्यमुक्षेमामृतातु यो रुद्रात्नो यो अप्सु यो औषधीषु यो रुद्रविश्वाभुवना विवेश तस्मै रुद्राय नमोऽस्तु रुद्राय नमस्ते रुद्रमन्योते शिवे नमः नमस्ते स्तनने बाहुभ्यामतते नमः या दिशस्वतमाश्वं बभूवते धनुः तपतया रुद्रमणया याते रुद्रजवातनोरप्रकाशने तया स्तनवासन्तमया गृहन्ता विजातसिः यामचिन्तन्तः तेव वृक्षस्तवे पुरुषजगत शिवे नवतिसात्वाकिरसाच्च वदामसि यथा न सर्वमिज्जगरेष्मकं समनासुताध्यभोचतति वक्ता प्रथमा देव्या विशुः अहिगसर्वाञ्जमे सर्वास्यातु धान्यः सव्यस्ताम्रो अरणुतभप्रस्य मङ्गलः ये चेमाकं रुद्राभितो दीक्षस्रिता सहस्रसो वै शाग्नेणमे नीलग्रीवो विलोहितः उतैनं गोपादिसन्नतसन्नतहार्याः उतैनं विश्वाभूतानि सदृष्टव्यात्मः नमोऽस्तु नीलग्रीवाय सहस्राक्षय निरुषे अतो यस्सत्वहं देभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरान्योज्यान् अवतत्यधनस्पन्दहस्राक्षसिते शिते निशीर्य संयानमिका शिवनस्मना भवा विद्यन्तरङ्गपर्दन विषय्योपानवग्मुताने सन्नस्येष्वापृष्णिङ्गतिः याते हृतिर्मिदष्टमहस्ते बभूवते धनुहतयास्मान् विस्पतस्त्वमेक्ष्मया परिभुजा नमस्ते अस्त्वायुधायानाथताय दृष्णवे बाहुभ्यान्तपधन्वने परिते धन्वनो हेतुरस्मान् वृणक्तविश्वतः तोयशिस्तदायस्मिन् निदेहित नमस्ते अस्तभगन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्यदिशाञ्चपते नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां सस्मिञ्जराजिषेते पथेनां पते नमो नमो बब्लिदाय व्याधिनानां पते नमो नमो हरिकेशायोपविधिने पुष्टानां पते नमो नमो भवस्ते हेत्यै जगतां पते नमो नमो पते नमो नमः सोतायाहञ्चाय वनानां पते नमो नमो रोहिताय स्तब्धयोक्षाणां पते नमो नमो मन्त्रिणय वाणिजाय कक्षाणां पते नमो नमो भवन्तये वारिवस्कृतायुष्णीनां पते नमो नमः क्रन्दयते पथेनां पते नमो नमः कृष्णवेदाय धावते सत्त्वनां पते नमः नमः सहमानाय व्याधिना व्याधिनेनां पते नमो नमः कग्वाहिनि शङ्गिने स्तेनानां पते नमो नमः तस्कराणां पते नमो नमः वञ्चिते परवञ्चिते स्थायुनां पते नमो नमः निजर्वे परजलायारण्यानां पते नमो नमः सीताभिध्वजिघात्मसज्जं कृष्णतां पते नमो नमः शुभभ्योनक्तञ्जरव्यात् पते नमो नमः कृष्णगिरिजराय पुरुञ्चानां पते नमो नमः विषभद्भ्योदन्वाद्भ्यश्च वो नमो नमः तन्वालेभ्यः प्रतिदधानेभ्यश्च वो नमो नमः आदित्येभ्यो विश्वेभ्यश्च वो नमो नमः सद्भ्यो विजिभ्यश्च वो नमो नमः वो नमो नमः स्वपद्भ्यो जागृद्भ्यश्च वो नमो नमः तिष्ठद्भ्यो धावद्भ्यश्च वो नमो नमः सभाभ्यः सभापतिभ्यश्च वो नमो नमः स्वेभ्यो स्मृतिभ्यश्च वो नमः नमः व्याधिनेभ्यो विविद्यन्तेभ्यश्च वो नमो नमः उपनाभिश्रमतिभ्यश्च वो नमो नमः दृश्येभ्यो वृषपतिभ्यश्च वो नमो नमः पुरातपतिभ्यश्च वो नमो नमः
नमो गणेभ्यो गणपतिभ्यश्च नमो नमः विरूपेभ्यो विश्वरूपेभ्यश्च नमो नमः महद्भ्यः क्षुल्लकेभ्यश्च नमो नमः रथेभ्यो रथेभ्यश्च नमो नमः नमो नमः सेनाभ्यश्च सेनानिभ्यश्च नमो नमः क्षत्रुभ्यः संगीतृभ्यश्च नमो नमः क्षभ्यो रथकालेभ्यश्च नमो नमः कुलालेभ्यः कर्मालेभ्यश्च पुञ्जिष्टेभ्यो निषादेभ्यश्च नमो नमः शुक्रेभ्यो धर्मकृभ्यश्च नमो नमः देवेभ्यः सुनिभ्यश्च नमो नमः स्वाभ्यः स्वपतिभ्यश्च नमः रुद्राय च नमः शर्वाय च पशुपतये च नमो नीलग्रीवाय च शतकण्ठाय च नमः कपन्धिने च व्यक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमः त्रिताय च विष्टाय च चेषुमते च नमः ह्रस्वाय च वामनाय च नमः बृहते च वर्षेशे च नमः वृषसमृद्धने च मौर्याय च प्रथमाय च नमः अश्वय च गिराय च शीघ्राय च नित्याय च वस्वन्याय च नमः स्रोतस्याय दीप्त्याय च नमः ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमः मध्यमाय च अपकल्पाय च नमः जगन्याय च बुद्ध्याय च क्षेम्याय च नमः वर्याय च खल्याय च श्लोक्याय च वसान्याय च नमः वन्याय च कक्षाय च नमः सर्वाय च प्रदसर्वाय च नमः आक्षेणाय च आसुराय च नमः स्वराय च वभिन्दते च वरोधने च नमः बिल्मने च कवचने च नमः श्रोतासुरसेनाय च नमः दुन्दुभ्याय च हनन्याय च नमः तृष्णवे च प्रमुषाय च नमः धोताय च प्रहिताय च नमः संगिणे च सदमते च चायदिने च नमः स्वायधा सुधन्मये च नमः सृचाय च पच्याय च नमः काट्याय च नीप्याय च नमः सूर्याय च सरस्याय च नमः नाज्याय च वसन्ताय च नमः कुप्याय च वट्याय च नमः वष्ट्याय च वष्ट्याय च विद्याय च मित्याय च तप्याय च नमः वात्याय च रेश्म्याय च नमः वास्तव्याय च वास्तपाय च नमः सोमाय च रुद्राय च नमः ताम्राय च अरुणाय च नमः संग्राय च पशुपतये च नमः अग्रे वधाय दूरे वधाय च नमः हन्त्रे च हनीशे च नमः वृक्षेभ्यो हरिकेशेभ्यो नमः ताराय नमः शम्भवे च नमः योभवे च नमः शङ्कराय च महेश्वराय च नमः शिवाय च सर्वत्राय च वार्याय च नमः प्रतरणाय चोत्रणाय च नमः तार्याय च राध्याय च नमः शिष्याय च फेन्याय च नमः सिकच्याय च प्रवहार्याय च नमः निरन्याय च प्रभृत्याय च नमः किंसलाय च क्षयणाय च नमः कवन्यप्लस्याय च नमः गोष्ठ्याय च गुरुह्याय च नमः तल्प्याय च गेह्याय च नमः काट्याय च कपरेष्ठाय च नमः हृदयाय च मेष्याय च रहिष्याय च नमः शुष्क्याय च हृत्याय च नमः लोप्याय च लप्त्याय च नमः ऊर्म्याय च सूर्म्याय च नमः पन्याय च पर्णसिद्ध्याय च अभिज्ञे च नमः आख्यदते च प्रख्यदते च नमः कृतेभ्यो देवानागमृतेभ्यो नमः विक्षीणकेभ्यो नमः विचन्वक्तेभ्यो नमः निरहतेभ्यो नमामि वक्तेभ्यः जराबन्धस्पते दरिद्रं निलोहिता मेषां पशूनामाभिर्मा रोम येषां किञ्चनमोतु याते रत्र शिवा तनो शिवा विस्वाह भेषजे शिवा रुद्रस्य भेषजे तया नमणीवसे हिमागुरुत्राय तपसे कपर्दिने क्षेद्वीराय प्रभरामहे मतं यथा न समषद्विपदे चतुष्पदे स्वमुष्टङ्ग्रामे तनमय स्फुलिति क्षेद्वीराय नमसा विधेमते यच्छञ्च योश्चमदराज्ये पिता ततश्चमतवरुद्रप्रणीतौ मानव महान्तमतमानार्भकं मानवक्षन्तमतमानक्षितं मानवदेव पितरं मातरं प्रियामानस्तनवरुद्रीषः तनयमान आयुष्मानो घोषमानस्वे श्रीरीषः वीरान्मानो प्रभावितो धर्ष्मन्तमसा विधेमते आरात्ते गोपनवतपुरुषग्ने रक्षा च नतिचिव ब्रूहि यदा च सम्यच्छद्विरहस्तु हि श्रुतं गर्तसदं यवानमृगन्नभेमपर्णं कर्मणाजिरित्रे अन्यन्तास्मिन्नबन्धुसेनाः परिणरुद्रस्य हेतुर्वणक्तपरित्वेषसुमकरघायोः वस्त्रामघवद्भ्यस्तनुष्वमीध्वस्तोकायतनयामृडया शिवान सुमना भवा परमे वृक्षाय निधाय कृतमसानाचर्मा किंपे प्रदागे विक्रीदिविलोचनमस्ते अस्त भगवः यास्ते सहस्रमहेत योन्यमस्मनुपन्तता बाहवोस्तव हेतयः तासामीशान भगवपराचीनं खाकृति सहस्राणि सहस्रसो ये रुद्रादिभूम्यां तेषां सहस्रयो जन्मधर्मान् कर्मसि ये अंतरिक्षीय दिव्येषामन्नं वातो वर्षमिषवस्तेभ्यो दशप्राचेर्दशप्रतीचेर्दशोदिचेतसोर्ध्वास्तेभ्यो तेयन् विष्णो यश्चनोद्वेष्टतं वोजम्भे ददामि त्र्यम्बकं यजामहे सुगन्धं पुष्टवर्धनं मुबारकमन्दनान् नित्यं यो अप्सुयो षडीशयो रुद्र विश्वाभवना विवेशस्मै रुद्राय नमोऽस्तु शान्ति शान्ति शान्तिः नमस्ते रुद्रमन्यवतो तेषवे नमः नमस्ते अस्तन्वने बाहुभ्यामते ते नमः यातिशस्वतमाशवं बभूवते तनः चवातर्या यातवतया नवरुद्रनोडया रुद्रपरात्कास्नितयानस्तनवासन्तपयागिरसन्त यामशङ्करसन्तहस्तेपि वृक्षस्ते शिवां गिरत्रतां क्रमायकं सेपुरन्यगतौ गिरिसाच्चावधामसि यथा न सर्वमिच्चकरक्ष्मकं समनसुताद्यवचतधवक्ता प्रथमदेव्याभिषकाहेतु सर्वां जम्भयं सर्वास्यातधान्याः सव्यस्ताम्रो अरणुतभद्रस्तमङ्गलः अवितो दीक्षस्रदासहस्रसो वै शाग्निहेडमः सव्योवसत्पति नीलग्रीवाविलोहितः उतैनं गोपाद्रसन्ददृसन्नधार्याः उतैनं विश्वाभूतानि नमोऽस्ति नीलग्रीवाय सहस्राक्षाय मीढुषे अथ यः सत्त्वानुहन्तेभ्यो नमः प्रमुञ्च धन्वनस्त्वं अवतत्यधः स्वं सहस्राक्षसिते शिधे निशीर्य शल्यानामका शिवान सुमना भवा विद्यधरक्कवर्दिनवशल्यावाणवग्नुता आभुरश्चङ्गति याते हेतिर्मिषस्तमहस्ते बभूव तेदन्हतयास्मान् विश्वतस्वं यक्ष्मया परिभुजा नमस्तेस्त्वायुधायाना तथाय दृष्णवे वाभ्यामते नमो परिते धन्मनो हेतिरस्मान्नक्य विश्वतः ध्वयशिस्तवायस्मिन्निते हितं नमस्तेऽस्तु भगन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुराकाय त्रिकाग्निकालाय नीलक
नीलकंठाय मृत्युंजयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः। नमो हिरण्यवाहवे सेनान्ये दिशाञ्चपते नमो नमः। क्षेभ्यो पशूनां पते नमो नमः। सस्पुञ्जराय तुषेमिते पतेनां पते नमो नमः। पपुलिसाय व्याधिनेनानां पते नमो नमः। हरिकेशाय उपवितिने पुष्टानां पते नमो नमः। भवस्तेत्यै जगतां पते नमो नमः। चैत्राणां पते नमो नमः। स्तोताय हन्त्याय वनानां पते नमो नमः। रोहिताय स्तोत्रवृक्षाणां पते नमो नमः। मन्त्रिणे वाणिज्याय कक्षाणां पते नमो नमः। भवन्तये वारिवस्कृताय उच्चैर्घोषाय क्रन्दयते पथ्येनां पते नमो नमः। कृष्णवेदाय भावते सत्त्वनां पते नमः। नमः सहमानायिनि व्याधिना व्याधिनेनां पते नमो नमः। खड्वानि शङ्गिने स्तेनानां पते नमो नमः। तस्कराणां पते नमो नमः। वञ्चते वञ्चते स्थायुनां पते नमो नमः। निचर्वेवरजरायारण्यानां पते नमो नमः। श्राविध्वजघातं तज्जनं कृष्णदां पते नमो नमः। स्वप्यनर्दञ्जनप्यप्रगुण्डानां पते नमो नमः। कृष्णकृत्राय विश्वरूपेभ्यश्च वो नमो नमः। महद्भ्यः वो नमो नमः। रथिभ्यो रथेभ्यश्च वो नमो नमः। रथेभ्यो रथपतिभ्यश्च वो नमो नमः। वो नमो नमः। क्षत्रिभ्यः संहृतेभ्यश्च वो नमो नमः। तक्षभ्यो रथधारेभ्यश्च वो नमो नमः। कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः। निष्ठेभ्यो वो नमो नमः। शूद्रेभ्यो धन्वतेभ्यश्च वो नमो नमः। वृद्धिभ्यः स्वनिभ्यश्च वो नमो नमः। स्वभ्यः स्वपतिभ्यश्च वो नमः। नमो वाच रुद्राय नमः। शर्वाय च पशुपते च नमः। नीलग्रीवाय च सतिकण्ठाय च नमः। कपर्दिने च व्यक्तदेशाय च नमः। सहस्राक्षाय च शतधन्वने च नमः। दिशास्य पुष्टाय च नमो ह्रस्वाय च वामनाय च भगवते च ईशे च समृद्धे च मग्नियाय च प्रथमाय च नमः। आश्विनाय च वीराय च शीघ्राय शीघ्राय च वस्वन्याय च स्रोतस्य दीप्याय च नमो। ज्येष्ठाय च कनिष्ठाय च मुखोराजाय च अपराजाय च मौजमाय च पगल्भाय च नमो। जगन्याय च बुद्धियाय च प्रसव्याय च मयाम्याय च क्षेम्याय च नमो। वर्याय च खल्याय च श्लोक्याय च वसान्याय च मौन्याय च कक्षाय च नमः। सर्वाय च प्रतसर्वाय च वदन्यते च नमो। वर्मिणे च प्रोधिने च नमो। बिल्मिने च कवचने च नमः। स्वसेनाय च नमो। दुन्दुभ्याय च हनन्याय च नमो। दृष्णवे च प्रमुषाय च नमस्ते नमस्वाय सदने च मसृत्याय च बच्चाय च मकार्चाय च दीप्याय च मसूर्याय च सरस्याय च नाज्याय च वसंताय च कुप्याय च वट्याय च वर्ष्याय च वर्ष्याय च विचिप्याय च मित्र्याय च तप्याय च नमवाद्याय च रेश्म्याय च नमवास्तव्याय च वास्तवाय च नमः। सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमश्चंगाय च पशुपते च मुग्राय च भीमाय च नमः। ग्रेवधाय दूरेवधाय च हनीषे च मुक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः। शम्भवे च मयोभवे च नमश्चंकराय च महेश्वराय च शिवाय शिवधराय च नमस्तीत्याय च पूज्याय च मुखार्याय च वार्याय च वक्रतनाय च चोत्रनाय च राज्याय च मस्तिष्क्याय च फेन्याय च मस्तिकच्चाय च प्रभार्याय च मिरिण्याय च प्रवत्याय च नमः। किंसलाय च क्षेणाय च नमः। कमर्दिनाय च प्लस्त्याय च नमः। गोष्ट्याय च गुर्याय च दाफरेष्टाय च नमः। हृदयाय च येष्प्याय च कागुं सव्याय च रस्याय च मस्तुष्याय च हृत्याय च नमोलोप्याय च लप्याय च नमोर्म्याय च सूर्म्याय च नमः। पगरमाणाय च विघ्नते च नमः। अक्षतते च प्रक्षतते च नमः। कृतेभ्यो देवानागमृतेभ्यो नमः। विक्षेणकेभ्यो नमः। विचन्वक्तेभ्यो नमः। ग्रहतेभ्यो नमः। वक्तेभ्यः दरिद्रं लोहिताय येषां पुरुषाणां येषां पशूनां नाभिर्मा रोमये शाङ्किञ्चनामोतो याते रत्र शिवा तनो शिवा विश्वाह वेशजी दया नमि दिवसे मगुरुद्राय तवसे कपर्दिने क्षेत्रीराय प्रभरामहे मतिं यथा न शमषद्विपदे चतुष्पदे अस्मिन्नात्रं मृणाद्रोतनामय क्षेत्रीराय नुषा देवते इष्टदेवश्चमद्राज्ये पिता तदस्य मतवृद्रप्रणीतो माना महान्तपमानात्भकमानक्षन्तपतमानक्षितं मानवदीप पितरमोतमातरं मानस्तोकेतनयमानायुषमानो घोषमानस्वेक्षुरीर्षावीरानो प्रभावितो विधरष्टुमन्तनमशा विधेमते आरात्रे गोपनोतपूर्षग्ने क्षेत्रीराय सुमस्मिते अस्तु सर्वय षड्विवृहास्तु हि स्रोतङ्कर्तव्यवान्मदन्यभेममहत्सङ्क्रमणाजरितवान् अन्यन्तास्मिन्नवसेनाः परिणवरुद्रस्य हेतरुणक्तपरित्वेष समितराधायो मघावद्भ्यस्तनिष्वमेष्वस्तोकायतनयामृडयामीढष्टमसपतमशिवानश्मनावः परमेष्ठायतनयधायत्समसानाचरणाग्रतनागी शास्ते सात्रग्मिहतयोन्यमस्मिन्नवन्दताः सहरणाः बाहुवस्तव हेतयः साशांशानपराचिनाथाकृति ये रुद्रादिभूम्या तेषां सहदेवजन्मधन्वान् तमसि अस्महत्यनवेऽन्तरिक्षे भवाधी नीलग्रीवास्य घण्टाः सर्वराक्षमाचराः नीलग्रीवादिक्षेर्घण्टाजपकं रुद्रापस्कृताः ये वृक्षेषु सस्पिञ्जरा नीलग्रीवाविलोहिताः ये भूतानां
नामधिपते विश्वासकवर्धनः येनेषु विद्यन्ति पात्रेषु पिबतो जनानो अयवदाय यव्यताय तीर्थानि प्रचरन्ति श्रीकान्तं शङ्करः य एतावन्तश्च भूयाग्निस्तश्च जुसोरत्रावति स्थिरे सहस्रो जनवधनान् तन्विषे नमो रुद्रेभ्यो ये पृथिव्यां ये नरिक्षे दिव्ये शामन्नं वातो वर्षमशुष्टेभ्यो दशप्राचेर्दशक्ष्णादशप्रतिचेत् दशोर्ध्वास्तेभ्यो नमस्ते नामणेन्द्रते दुष्मो यश्च न द्वेष्टितं भोजम्भे ददामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं यो रुद्राग्नौ यो अप्सु यो शीर्षो यो रुद्रा विश्वा भुवना विवेश तस्मै रुद्राय नमोऽस्तु शान्ति शान्ति शान्तिः नमस्ते रुद्रमन्यवो देशवे नमः नमस्ते स्तन्मने बाहुव्यां वदते नमः या देशस्य वदमासु बभूवते तनुर्षवा सर्व्याय यादे रुद्रशिवातनोरघोरापापरास्मितया स्तन्वासन्तं याग्निशतापिचाकसीः यामिषङ्गिरसन्तहस्ते वृक्षस्तवेशाङ्गिरसरां परमाहिंसे गिरिसाच्च वदामसि यथा न सर्वमिज्जगद यक्ष्मकं समनसुताद्यवचत भक्ता प्रथमोदव्या विश्वदाहित सर्वां जम्भयं सर्वास्यातु धान्यः सव्यस्ताम्रो अरणोतभ्रस्तमङ्गलः ये चेमानुद्राब्ददीक्षिता सहस्रसो वै साग्निहेडयनः सव्यावसर्पति नीलग्रीवविराजताप्तैनुभापार्याः नमस्ते नीलग्रीवाय सहस्राक्षामीर्षे अथो यः सर्वदेभ्यो नमः ब्रह्मन्तधनवनस्त्वमयोराग्नियोज्याम्यास्ते हस्तेश्वरातमकोपा स्वसहस्राक्षसिते सुजयनिशीर्य शय्यानमः शिवसमनाभा विद्युन्दनप्रकर्तनविषय्यावाणवाग्नताने सन्नस्येषाप्रश्नगतिः हस्ते बभूवते तन्होदयास्मान् निस्पतस्मं यक्ष्मया परिभुजा नमस्कास्त्वायुधायाना तथा दुष्णवे वाभ्यामते तेन मा बाहुभ्यां तव धन्मने रस्मान् ऋणक्त विश्वतः तोयशिस्तवाय अस्मिन्निगहितं नमस्तेऽस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे तेनान्ये दिशाञ्चपते नमो नमः वृक्षेभ्यो हरिकेशेभ्यः पशूनां पते नमो नमः सस्मिञ्जराय श्रीमते बब्लधाय व्याधिनानां पते नमो नमः हरिकेशायोपविजने पुष्टानां पते नमो नमः भवते हेत्यै जगतां पते नमो नमः रुद्राय तदामने पते नमो नमः स्वतायाहञ्चाय वनानां पते नमो नमः रोहिताय स्तोत्रवृक्षाणां पते नमो नमः मन्त्रिणे वाणिज्याय कक्षाणां पते नमो नमः भवन्तये वारिवस्त्राय पते नमो नमः